वाच सर्व स्वमति परिणामावधिगृणन् ममाप्येष स्तोत्रे हर निरपवाद परिकरम् अतीतः पन्थानं तवच महिमावान् मनसय रतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वच परममृतं निर्मितवत स्तव ब्रह्मन् किं वारपि सुरगुरोर्विस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता ऐश्वर्यं यत्तत् जगदुदय रक्षा प्रलयकृत् त्रैवस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानाम्।